गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्परां। परम सम्माननीयाः व्यासश्री परिवारस्य महामान्याः सदस्याः, अद्य तु अस्माकं श्री परिवारस्य व्याख्यानक्रमे पंचषष्टितमं व्याख्यानं भवति। यत्र तु भारतस्य लब्धप्रतिष्ठाः युवानः प्रथितयशस्काः, विशेषतः उत्तरप्रदेशस्य प्रथितयशस्काः कवयः, समालोचकाः, गवेषकाः, अस्माकं मित्रमणयः अरविन्द तिवारी महोदयः अद्य व्याख्यातृत्वेन अस्माभिः सह संयुक्ताः सन्ति। पुनश्च भवतां स्वागतार्थम् अस्माकं गुरुपादाः प्रमोदचन्द्र मिश्रवर्यः समागताः सन्ति। संयोजनार्थं प्रशांत कुमार महला महोदयः वरिष्ठ आचार्य रायगढ़ विश्वविद्यालयस्य सन्ति। अनेनैव प्रकारेण कार्यक्रमं वयं परिचालयामः। अहं तु इदानीम् अनुरुन्धे प्रशांत कुमार महला महोदयः मङ्गलाचरणम् उपस्थाप्य एव कार्यक्रमं प्रचारयन्तु। वस्तुतः अहं तु परीक्षायां व्यस्तः अस्मि, एतदर्थम् इदानीं ते परिचालयन्ति, किन्तु अहं नास्ति, अहं शृणोमि सर्वम्। अस्तु, दुर्गाशरणं नास्ति वा? नास्ति। अस्तु। ओ नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अयिमान्याः महर्षि राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः शतकाव्य व्याख्यानमालायाः अंगभूतस्य अर्वाचीन व्याख्यानमालायाः इति कार्यक्रमस्य सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः आचार्याः हरेकृष्ण सत्पथी महोदयाः, जेतु भवन्ति भारतमातुः योग्यपुत्रेषु अन्यतमाः, बहूनां विश्वविद्यालयानां कुलपतिचराः, भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः। ते कार्यक्रमस्य प्रारम्भे अस्माकं समेषां कृते आशीर्वचनं यच्छन्ति। अस्य कार्यक्रमस्य किम् उद्देश्यं, किं रहस्यं तत्सर्वम् उपस्थापयन्ति। तेषां चरणकमलयोः आदौ अहं प्रणतिततिः विनिवेदयामि, अपि च व्यासश्री परिवारपक्षतः तेषां स्वागतं करोमि। पुनश्च अस्माकं ये भवन्ति अपरे आचार्याः, ते भवन्ति साहित्यशास्त्रेषु तलस्पर्शिणः विद्वांसः। न केवलं साहित्यशास्त्रे, ते भवन्ति योगविदः। योगशास्त्रे तेषां महती गतिः वर्तते। तेषां मुखारविन्दे साक्षात् सर्वशुक्ला सरस्वती एव निवसति। ते यत्किमपि कथयन्ति तत्सर्वं कविता आकारेण निर्गच्छति। इदानीं भवन्तः कियत्कालात् अनन्तरं श्रोष्यन्ति तेषां कथं तेषां वाणीः सरस्वती स्वयमेव तेषां मुखे उचित्वा प्रयच्छन्ति, उपस्थापयन्ति। ते स्वागतं करिष्यन्ति औपचारिकरूपेण अस्य कार्यक्रमस्य। अत्र ये सर्वे गवेषकाः, मार्गदर्शकाः, ये तावत् सर्वे श्रोतारः सन्ति, तेषां ते स्वागतं करिष्यन्ति। ते भवन्ति अस्माकं प्रातः स्मरणीयाः आचार्याः प्रमोदचन्द्र मिश्र महोदयाः। इमे अस्माकं समेषां गुरवः महान्तः कवयः, महान्तः आलङ्कारिकाः भवन्ति। तेषां किं वा अहं कथयामि इति हेतोः वचसा तेषां गुणकीर्तनं कर्तुमहं सम्पूर्णः अक्षमः अस्मि इति हेतोः तेषां स्वयमेव परिचयः भवन्ति। इति हेतोः तेषां चरणकमलयोः अहं व्यासश्री परिवारपक्षतः साधुवादं कृतज्ञतां प्रणतिततिः विनिवेदयामि। पुनश्च महदिदं सौभाग्यम् अद्य अस्माकम् आमन्त्रणं स्वीकृत्य जे अस्माभिः सह संयोजिताः सन्ति आधारपुरुषत्वेन, ते भवन्ति अरविन्द कुमार तिवारी महोदयाः। तेषाम् अद्य विषयः वर्तते कविवर वासुदेव द्विवेदी शास्त्रीणां काव्येषु गवेषणाधारा। इमे अरविन्द कुमार तिवारी महोदयाः उत्तर प्रदेशे नांगला बागपत इति स्थाने
अवस्थितस्य आदर्श वैदिक विद्यालयस्य आचार्याः भवन्ति। बिहार राज्यस्य गोपालगंज जिलायां मटिहानी माधव ग्रामे ब्राह्मण परिवारे श्रीमुख शाण्डिल्य गोत्रे तत्र मार्च मासस्य 10 दिवसे 1979 ख्रीष्टाब्दे येषां जन्म। पितृनाम भवति शाल्क तिवारी, माता च दुर्गावती देवी। काश्यां वासुदेव द्विवेदिनः तत्त्वावधानेन येषाम् अध्ययनादिकम् अभवत्। सांख्ययोगे इमे तलस्पर्शिनः विद्वांसः भवन्ति। येषां शोधप्रबन्धः वर्तते शुक्तिदीपिका सांख्यतत्त्वकौमुद्योः तुलनात्मकम् अध्ययनम् इति विषये। येषां 40 शोधनिबन्धाः प्रकाशिताः सन्ति। तत्र संस्कृत निबन्धाञ्जलि कश्चन तत्र निबन्धः ग्रन्थः वर्तते। तत्र वैदिक खण्डे 3 निबन्धाः, औपनिषद खण्डे 6 निबन्धाः, पौराणिक दार्शनिक खण्डे 12 निबन्धाः, साहित्य खण्डे 15 निबन्धाः, पुनश्च विविध खण्डे 12 निबन्धाः प्रकाशिताः सन्ति। अतः तेषामपि अत्र कार्यक्रमे व्यासश्री परिवार पक्षतः तेषामहं स्वागतं करोमि। ते अस्माकम् आमन्त्रणं स्वीकृत्य अत्र अद्य उपस्थिताः भविष्यन्ति। पुनश्च अस्य कार्यक्रमस्य ये भवन्ति समन्वयकाः, ते भवन्ति अस्माकं समेषां प्रियाः, साहित्यशास्त्रेषु अलङ्कारशास्त्रेषु कृतभूरि परिश्रमाः आशु कवयः श्रीमन्तः बुद्धेश्वर षडङ्गिनः। ते छात्राणां कृते दत्तप्राणाः सन्ति। छात्राणाम् उपकारार्थं सदैव नूतनं कार्यक्रमस्य आयोजनं कुर्वन्ति। इति हेतोः तेषामपि अत्र अहं स्वागतं करोमि। इदानीम् अत्र ये सर्वे उपस्थिताः सन्ति तेषाम् औपचारिकरूपेण स्वागतार्थम् अहम् इदानीम् अनुरुन्धे अस्माकम् आचार्यान् प्रमोद चन्द्र मिश्र महोदयान्। कृपया अत्र उपस्थितेभ्यः सर्वेभ्यः औपचारिकरूपेण भवन्तः स्वागतं कुर्वन्तु इति। आचार्याः। चतुर्मुखमुखं भोजवनहं सवधर्मम मानसे राजतन्नित्यं सर्वशुक्ला सरस्वती। परमवन्दनीयाः अध्यक्ष महोदयाः, उपस्थिताः विद्वत्तल्लजाः, अस्माकं सर्वेषां संस्कृतज्ञानां परमं सौभाग्यं यत् प्रतिरविवासरम् एवं कश्चित् मनोहरः कार्यक्रमः आयोज्यते व्यासश्री परिवार पक्षतः, यत्र समग्र भारतवर्षस्य संस्कृत प्रियाः तलस्पर्शिनः विद्वांसः आगत्य अंशग्रहणं कुर्वन्ति, नवीनान् विषयान् एव शृण्वन्ति। इदमेव वैशिष्ट्यम् अस्य अनुष्ठानस्य, यत्र अद्य व्याख्यानं वर्तते व्यासश्री परिवार प्रायोजितं 66तमम् अर्वाचीन काव्यमाला व्याख्यानम्। अर्वाचीन काव्यमाला व्याख्यानम् एवं भूते व्याख्यान क्रमे विषयः वर्तते अद्य कविवर वासुदेव द्विवेदी शास्त्रिणां काव्येषु गवेषणाधारा। एवं भूते कार्यक्रमे अध्यक्षतां कुर्वन्ति विश्वविख्याताः वाग्मिनः कुलपतिचराः आचार्यः हरे कृष्ण शतपथी महोदयाः। तेषां कृते आदौ स्वागतं कुर्मः। देवभाषा विश्वभाषा संस्कृताख्या मनोहरा तस्या रहस्य बोधार्थं व्यासश्रीर्यतते निशम्। व्यासश्री किं करोति? देवभाषायां किं रहस्यं वर्तते तस्य उन्मोचनार्थं निरन्तरं यतते। अतः व्यासश्री परिवारः अंधकारे स्यात्, किन्तु कश्चित् अपूर्वः आलोकः तत्र आगच्छति। तस्या आलोकदातारो विज्ञा सूर्यसमाभूमि जेषां सत्कौलपत्येन प्रीता पूर्वं वसुन्धरा। एवं भूतः कश्चित् अपूर्वः आलोकः आगच्छति तं परिवारं प्रति। समग्र व्यासधरणी आलोकिता भवति। ते भवन्ति अस्माकम्
आचार्य प्रवराः कुलपति वराः हरे कृष्ण सत्पथि महोदयाः हरे कृष्णाभिधा विज्ञा अध्यक्षा ते सभास्थले तेषां सुस्वागतं कुर्वे व्यासश्री ज्ञानमण्डले अस्मिन् व्यासश्री ज्ञानमण्डले तेषां सूर्यसदृशानां विदुषां वयं स्वागतं कुर्मः येषाम् आलोकेन समग्र संस्कृत जगत् निरन्तरम् एव आलोकितं भवति। विशेषतः अस्माकं व्यासश्री पीठं तत्र सर्वप्रथमं वयं शृण्मः वेदवाणी दुर्गाशरणरसंज्ञानां रथानां वेदपाठिनां सादरं स्वागतं कुर्वे कार्यारंभे श्रुतिप्रिये एवं भूते मनोहरे कार्यक्रमे जे वेदपाठं कुर्वन्ति प्रति रविवासरम् अद्य तु ते न सन्तु नाम परन्तु तेषां कृते वयं निरन्तरं स्वागतं प्रकाशयामः। किन्तु संयोजनं कुर्वन्ति आचार्यः प्रशांत कुमार महला महोदयः रायगंज विश्वविद्यालयस्य संस्कृत विभागस्य आचार्यः। यदा मनः अशान्तं भवति तदा एते प्रशान्तः आगत्य अस्माकं सर्वेषां मनसि शान्तिम् उत्पादयन्ति। संस्कृत जगति अद्भुतानां कार्यक्रमाणां संयोजनं कृत्वा एते सर्वेषाम् आनंद प्रदायकः भवन्ति। अशान्तानां प्रशान्त्यर्थं येषां चेष्टा महीयसी सस्नेहं स्वागतं तेषां प्रशान्तानां सुभद्रुषां तेषां वयं स्वागतं कुर्मः। न केवलं एतत् अस्माकं अत्र कार्यक्रमे बुधानां बोधवृद्ध्यर्थं जतन्ते समन्वयकाः षडङ्गिनः बुधेश्वर षडङ्गिनः तेषां वयं स्वागतं कुर्मः। बुधानां बोधवृद्ध्यर्थं येषां चेष्टा प्रतिक्षणं स्वागतं स्वागतं तेषां बुद्धेश्वर षडङ्गिनां तेषां वयं स्वागतं कुर्मः। अद्य विषयः वर्तते कविवर वासुदेव द्विवेदी शास्त्रिणां काव्येषु गवेषणाधारा। एतद् विषये जे अस्माकं कृते मुख्याः आलोचकाः सन्ति डॉक्टर अरविंद तिवारी महाभागाः तेषां वयं स्वागतं कुर्मः। श्रीमताम् अरविन्दानां तिवारीणां सुमेधसां सादरं स्वागतं कुर्वे व्यासश्री ज्ञानमण्डपे। अस्मिन् ज्ञानमण्डपे व्यासश्री ज्ञानमण्डपे वयं तेषां स्वागतं कुर्मः। नवीनानां ज्ञानानां परिवृद्ध्यर्थम् एवं भूतः कार्यक्रमः सर्वेषां परम सहायको वर्तते। केवलं एतत् न अत्र समग्र भारतवर्षस्य प्रसिद्धाः विद्वांसः समवेताः भवन्ति। अतः तेषां कृते स्वागतं विज्ञापयामि। येषां प्रज्ञाधनानां सुविमलमनसां कोविदानां बुधानां संगत्या राजतेन सकल सुखमयी व्यासभूमिर्मनोज्ञा। यं व्यासभूमि येषां बुधानां संगत्या राजते जे विज्ञा कार्यदक्षा नय विनययुता देववाग रक्षणोत्काः देववाण्याः रक्षणार्थम् एते उत्काः उत्कण्ठिताः भवन्ति। जे विज्ञा कार्यदक्षा नय विनययुता देववाग रक्षणोत्काः तेषां सुस्वागतं नो नव विषयास्वादने तत्पुराणां नव विषयास्वादने प्रति रविवासरं नवीनाः विषयाः एव आगच्छन्ति तेषाम् आस्वादने तत्पराः सन्ति। ये संस्कृतप्रियाः विद्वत्प्रवराः तेषां कृते स्वागतं सुस्वागतं। जयतु भारतं जयतु संस्कृतम्। वयं कृतकृत्याः भवन्तः श्रुतवन्तः सर्वे अत्र ये उपस्थिताः सन्ति वस्तुतः इमे भवन्ति कविकोकिलाः। तत्र आङ्ग्लभाषया उच्यते स्पॉन्टानियस ओवरफ्लो इति। कविता भवति स्पॉन्टानियस ओवरफ्लो अर्थात स्वतः जेषां वा यस्य कण्ठतः निर्गच्छति
सा भवति कविता। भवन्तः श्रुतवन्तः सर्वे, अत्र किमपि नापेक्ष्यते अधिककथनस्य। इति हेतोः महोदयानां चरणकमलयोः पुनः एकवारं नतिततिः प्रणतिततिः विनिवेदयामि। अपि च अहं गौरवम् अनुभवामि, यतोहि इमे भवन्ति मम गुरवः। न केवलं मम, अत्र ये सर्वे उपस्थिताः सन्ति तेषां समेषामपि इमे भवन्ति गुरवः। एतादृशाः गुरवः येषां शिष्याणां भवन्ति ते खलु धन्यः एव। इति हेतोः पुनः एकवारं गुरुचरणानां चरणकमलयोः साधुवादं प्रणतिततिः विनिवेद्य अग्रे सरामः। भवन्तः जानन्ति अस्माकं अस्य कार्यक्रमस्य ये भवन्ति सभापतयः, इमे अपि महान्तः विद्वांसः भवन्ति, वाग्मिनः। न केवलम् अस्माकं भारतवर्षे, भारतात् बहिः अपि येषां महती ख्यातिः वर्तते। इति हेतोः ते कार्यक्रमस्य प्रारम्भे अस्माकं समेषां कृते आशीर्वादं प्रयच्छन्ति, पुनश्च अस्य कार्यक्रमस्य उद्देश्यं रहस्यं बीजं प्रकटीकुर्वन्ति। इति हेतोः इदानीम् अहम् अनुरुन्धे अस्माकं सभापति महोदयान् आचार्यान् हरेकृष्ण सत्पथि महोदयान् कृपया अस्य कार्यक्रमस्य उद्देश्यं रहस्यं बीजम् उपस्थापयन्तु, अपि च आशीर्वादेन अस्माकं सनाथि कुर्वन्ति इति। आचार्यः। धन्यवादाः, नमस्काराः सर्वेभ्यः, नमो नमः। अद्य अस्माकं परमं सौभाग्यं तत् एकं विशिष्टं विषयम् आधारीकृत्य विशिष्टाः विद्वांसः अरविन्द तिवारी महोदयाः स्वकीयं भाषणम् एव उपस्थापयिष्यन्ति। इतः पूर्वम् अस्माकं सर्वेषां गुरवः सुहृद्वर्याः सहृदयाः विशिष्टाः आलङ्कारिकाः प्रबोधचन्द्र मिश्र महोदयाः ते तु सर्वेषां कृते अभिनन्दनं कृतवन्तः। ततः पूर्वं कृतज्ञतार्पणम् अस्माकं समन्वयकवर्यैः बुद्धेश्वर षडङ्गी महोदयैः कृतं। महला महोदयैः संयोजना क्रियते। अतः अत्रापि अस्माकं बहवः सुहृदः सहृदयाः बान्धवाः कनिष्ठाः ज्येष्ठाः विद्वांसः अनुसन्धातारः छात्राः छात्राश्च संयुक्ताः सन्ति। तेभ्यः सर्वेभ्यः अस्माकं पक्षतः व्यासश्री परिवार पक्षतः शुभाकांक्षाः विनिवेद्यन्ते। श्रुतः अत्यजः विषयः सः महान् विषयः, अतीव गुरुत्वपूर्ण विषयः। कविवर वासुदेव द्विवेदी महोदयानां काव्य कदम्बकेषु गवेषणाधारा इति विषयम् आधारीकृत्य ये स्वकीयं भाषणम् उपस्थापयन्ति ते स्वयमेव विशिष्टाः कवयः। ते अपि आलङ्कारिकाः काव्यकाराः। अतीव सरसं सुन्दरं मधुरं काव्यं ते विरचयन्ति। ते अद्य उपस्थिताः वासुदेव द्विवेदी महोदयाः। ते तु महान्तः एव कवयः। तेषां रचनायां किमपि अभूतपूर्वं लालित्यं मया अनुभूतं, माधुर्यं मया अनुभूतं। यथा जयदेवेन उक्तं सरस कोमल कांत पदावलिं शृणु तदा जयदेव सरस्वतीम्। अहं तु कथयिष्यामि सरस कोमल कांत पदावलिं शृणु तदा वासुदेव सरस्वतीम्। वासुदेव द्विवेदी महोदयानां सरस्वती भाषा तादृशी माधुर्यमयी, तादृशी लालित्यमयी, तादृशी वैभवमयी, तादृशी ऐश्वर्यमयी, जां श्रुत्वा सर्वेषां पाठकानां श्रोतॄणां मनसि कश्चन अभूतपूर्वः आनन्दः भवति। सारल्यं तेषामेव रचनायाः आत्मभूतं तत्त्वम् इति कथयितुं शक्यते। सरल सरस सुन्दर मधुर वाणी भवति वासुदेव द्विवेदी महोदयानां भाषा वाणी वा रचना शैली। अतः भवतु सर्वे वयं शृण्वाः। अरविन्द तिवारी महोदयाः जैः बहु अध्ययनं कृतम्, अनुशीलनं कृतं। ते तु स्वकीयं भाषणं प्रदास्यन्ति। अहं सम्प्रति जात्रायां दीर्घयात्रायाम् अस्मि। अतः तथापि अहं संयुक्तः अस्मि। अहं केवलं श्रोष्यामि। ये अद्य अस्माकं व्यासश्री परिवारस्य सदस्याः संयुक्ताः तेपि धन्यधन्याः। कुतः एकं नूतनं विषयम् आधारीकृत्य ते श्रोष्यन्ति।
नूतनाः विषयाः वासुदेव द्विवेदी महोदयाः प्रतिगृहं परिचिताः तेषां रचना शैली जातृषी मनोहारिणी भवति तदर्थं ते प्रतिगृहमेव परिचिताः भवन्ति। अरविन्द तिवारी महोदयाः संस्कृतस्य प्रचारकः संस्कृतेः प्रचारकः पुनश्च महान रचनाकारः सारस्वत साधकः कविः अतः सर्वे वयं तेषाम् अभिनन्दनं कृत्वा तेभ्यः श्रोतुम् अत्र प्रस्तुताः भविष्यामः इति उक्त्वा पुनरेकवारं सर्वेभ्यः ज्येष्ठेभ्यः नमोवाकं विनिवेद्य ये अस्माकं तरुणाः विद्वांसः अनुसन्धातारः विद्यन्ते तेभ्यः सर्वेभ्यः शुभकामनां शुभाशीर्वादं विनिवेद्य विरमामि विस्तरात्। धन्यवादाः। नमस्कारः। वयं कृतकृत्याः आचार्याः यद्यपि भवन्तः सदैव कार्यव्यस्ताः सन्ति तथापि यथासमयम् अत्र उपस्थाय अस्मान् प्रचोदयन्ति अस्य कार्यक्रमम् अग्रे सारयन्ति इति हेतोः व्यासश्री परिवार पक्षतः भवतां चरणकमलयोः नतिततिः प्रणतिततिः विनिवेदयामि। तर्हि इदानीं सम्भवन्ति स अत्र सम्पादयति। अत्र बहवः सन्तोष चतुर्वेदिनः अस्माभिः सह संयोजिताः सन्ति अस्माभिः सह अस्ति इति हेतोः समेषां पुनः एकवारं स्वागतं कृत्वा वयम् अग्रे सराम प्रकृतम् अनुसराम। इदानीम् अहम् अनुरुन्धे अरविन्द तिवारी महोदयान् कृपया भवन्तः भवतां विषयम् उपस्थापयति। एकैश्वर्ये स्थितोऽपि प्रणतबहुफले यः स्वयं कृत्तिवासाः कान्ता सम्मिश्रदेहोऽप्यविषयमनसां यः परस्ताद्यतीनाम् अष्टाभिर्यस्य कृत्स्नं जगदपितनोभिर्बिभ्रतो नाभिमानः सन्मार्गालोकनाय व्यपनयतु सवस्तामसीं वृत्तिमीशः। सम्माननीयाः सभापतयः आचार्याः हरे कृष्ण सत्पथी महोदयाः साहित्य अकादम्याः संस्कृत प्रभागस्य संयोजकाः सुकवयः मान्याः प्रस्तावकाः आचार्य प्रमोद चंद्र मिश्र महोदयाः आलंकारिकाः माननीयाः संयोजकाः आचार्य प्रशांत कुमार महला महोदयाः समन्वयकाः अस्मन् मित्रमणयः इदानीं क्वचित् व्यस्ताः अपि संयुक्ताः बुद्धेश्वर षडंगी महोदयाः एवं अस्माकं अग्रजवर्यः डॉक्टर संतोष चतुर्वेदी महोदयः सहैव अन्ये सहृदयाः श्रोतारः। अद्य अस्माकं सौभाग्यं वर्तते यत् महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा संस्थानद्वारा व्यासश्री संस्थानद्वारा आचार्याणां वासुदेव द्विवेदी शास्त्री वर्याणां गुरुवर्याणाम् अस्माकं विशेषतः अस्माकं गुरुवर्याणां काव्येषु गवेषणाधारा इति विषयं समाश्रित्य अहं वक्तुकामोऽस्मि। आदौ तु अहम् आधमर्ण्यं प्रकटीकरोमि बुद्धेश्वर षडंगी महोदयं प्रति। ये हि अयं समयः अयमवसरः मदर्थं प्रदत्तः वर्तते। कवेः काव्यविषये चर्चा भवतु तस्मात् प्राक् कवेः विषयेपि काचित् चर्चा भवेत्। यतोहि कविरेव काव्ये पात्रीभूय प्रविशति। आचार्याः वासुदेव द्विवेदी शास्त्रिणः उत्तर प्रदेशस्य देवरिया जनपदस्य भवानी छापर ग्रामे 9 मार्च 1914 इति दिनाङ्के जन्म लब्धवन्तः। ततः बाल्यकालं सम्पूर्णमपि पित्रा साकं तेषां पितृचरणाः क्वचित् सर्वकार्य प्रभागे आसन्। तैः साकं भ्रामं तत्र तत्र संस्थानेषु पाठ अध्ययनं कारं एतेषामपि मनसि यायावरी प्रवृत्ति समागता आसीत्। राजस्थाने एव यत्र जैन विद्यालये एते अध्ययनं कुर्वाणाः आसन् तत्रैव कश्चन एतादृशः प्रबुद्धः विद्वान् आसीत् यः सर्वदा धारा प्रवाहं संमाडः आसीत्। गुरुवर्याणां मनसि ईर्ष्या
समाजाता ईर्ष्या संजाता समजायत तैः स्वकीय काव्यग्रन्थे इयं भावना प्रकटीकृता वर्तते यत् यदा ते भाषन्ते स्म संस्कृतं धाराप्रवाहं तदानीं मम मनसि ईर्ष्या भवति कदा अहम् एतत् समानः भवेयम्। इयमेव धारणा एनं विश्वविस्तृतं विद्वांसा कविम् अकरोत्। मान्याः एते स्वतन्त्रता संग्राम सैनिकाः अपि आसन्। स्मरन्तु भवन्तः यदा अस्माकं देशे स्वतन्त्रतान्दोलनं क्रियमाणम् आसीत् कांग्रेसस्य आन्दोलनं मुख्यरूपेण अंग्रेजो भारत छोड़ो आङ्ग्लाः त्यजत भारतम् इति विषयमाश्रित्य महात्मना गान्धिना यदा आन्दोलनं सञ्चालितमासीत् भारतवर्षे तदानीम् एते वाराणस्याम् आसन्। अध्ययनं विहाय एते स्वतन्त्रतान्दोलने समागताः किञ्च कारागारेऽपि निक्षिप्ताः। तदानीम् एतेषां मुखात् निर्गतमासीत् एकं प्रसिद्धं गानं तैः एव विरचितमस्ति। सादरं समीयतां वन्दना विधीयतां श्रद्धया स्वमातृभू समर्चना विधीयताम् आपदो भवन्तु वा विद्युतो लसन्तु वा आयुधानि भूरिशोऽपि मस्तके पतन्तु धीरता न हीयताम् वीरता विधीयताम् श्रद्धया स्वमातृभू समर्चना विधीयताम्। अयं यः स्वतन्त्रतायाः भावः एतैः प्रकटीकृतः तेन अस्माकं संस्कृतज्ञान चेतनायां राष्ट्रीय भावना समुद्भूता आसीत्। अस्तु एतावत् सर्वम्। यदा देशः अस्माकं स्वतन्त्रः सञ्जातः तदानीं स्वतन्त्रे एव दिनाङ्के अर्थात् 15 अगस्त 1947 एव तैः सार्वभौम संस्कृत कार्यालयस्य संस्थापना कृता। ततः आरभ्य संस्कृतस्य प्रचार प्रचारार्थं तैः सम्पूर्णमपि जीवनं प्रदत्तम्। मन्ये 60 मिताः ग्रन्थाः संस्कृत प्रचार विषयकाः एतैः गुरुवर्यैः रचिताः सन्ति। तत्र लघु लघु अपि सन्ति, तत्र विशालं महाकाव्यम् अपि अस्ति, एकं खण्डकाव्यम् अपि अस्ति। तेषाम् आदौ यद् रचितं वर्तते तदस्ति सुरभारती सन्देशः। अयम् अमर तत्र इदम् अमर काव्यमिति अहं वक्तुं शक्नोमि। मान्याः एतेषां चिन्तनम् आसीत् यतोहि आङ्ग्लैः अस्माकं संस्कृतिः दूषिता वर्तते किञ्च अस्माकं भाषा अपि इतः अपसारिता वर्तते। सर्वे जनाः आङ्ग्लं प्रति आकृष्टाः दृश्यन्ते। अतः अस्माकं संस्कृतिः कथं पुनः पुरातनी संस्कृतिः आगच्छेत्, कथं संस्कृतं तथाविधं राजताम् इति धिया एतैः एतद् कार्यं स्वीकृतम् अङ्गीकृतम्। तदानीम् एते यदा संस्कृतस्य प्रचारार्थं प्रति विद्यालयं प्रति संस्थानं प्रति गृहं सम्पूर्णस्यापि देशस्य भ्रमणम् एतैः कृतं। तदानीं यद् यद् अनुभूतं तत्सर्वं सुरभारती सन्देश महाकाव्ये रचितं वर्तते। एतत् कटु वर्तते। अतएव अस्मात् एव कारणात् अस्माकं संस्कृतस्य ये केचपि इतिहासलेखकाः सन्ति तैः अस्य महाकाव्यस्य तथा चर्चा न कृता यथाविधम् अत्र लिखितं वर्तते। एकः महाकविः हस्तौ उत्थाप्य इदानीं महर्षि व्यासवत् ब्रवीति अयि संस्कृतज्ञाः संस्कृतस्य रक्षणार्थम् एवं कुर्वन्तु किन्तु संस्कृतज्ञानां किं क्रियते निद्रा भग्ना न भवति। अयमेव विषयः मन्ये 5 प्रकरणेषु तत्र 37 सन्देशेषु 1907 श्लोकेषु निबद्धं वर्तते। विषयजातम् अहम् अत्र प्रकटीकरोमि। मान्याः अस्माकं गुरुवर्याणाम् अहम् अस्मि अन्तेवासी इति तु आदौ उक्तवान् अस्मि, किन्तु अस्माकं गौरवमस्ति अहं स्वाभिमानेन शिरः उन्नमय्य ब्रवीमि यदहमस्मि अस्य महाकवेः शिष्यः अन्तेवासी। शृण्वन्तु तावत् भवन्तः एतेषां काव्यरचनाविषयकं यत् किञ्चिदपि चिन्तनमस्ति तत्तु विलक्षणमेव। एते अद्यापि काव्ये लिखन्ति। काव्यं कथं जनाः रचयन्ति एतत् पृथक् तिष्ठतु। अहं किमर्थं रचयामि इति केचित् लिखन्ति यशसेऽथ धनाय, केचित् लिखन्ति यशसेऽथ धनाय, केचित् तोषाय, केऽपि कश्चित् जनता हिताय। एतन्मया तु लिखितं सकलं भूतानाम् उद्बोधनाय।
उद्बोधनाय जगतो भ्रमणं विधात। अर्थात काव्य प्रयोजनम अस्माकं गुरुवर्याणां दृष्टौ विदुषाम् उद्बोधनमस्ति। अस्माकं विद्वांसः सुप्ताः सन्ति, अस्माकं विद्वांसः संस्कृतस्य तथाविधं यदि अपेक्षितं कार्यमस्ति सर्वत्र न कुर्वन्ति इति तेषां हृदि यः उज्ज्वलितः भावः आसीत् स एव भावः अत्र प्रकटीकृतः वर्तते। पुनः विषयक्रमेण अहं तावत् ब्रवीमि। प्रथम प्रकरणे संस्कृत व्यवहार विषयिणी चर्चा वर्तते। अस्माकं व्यवहारे संस्कृतम् अस्ति, वयं वदामः, संस्कृतस्य सभायां चर्चां कुर्मः, किन्तु सामान्य जनजीवने अस्माकं मुखात् संस्कृतं न निस्सरति। अस्मिन् विषये ते मन्ये क्षुब्धाः इव किञ्चित् वदन् तावत् शृण्वन्तु। न सर्वं कण्ठगतमस्ति, तावत्तु किञ्चित् श्रावयितुमहम् ईहे। एते वदन्ति यदस्माकम् अयं सुरभारती सन्देशः संस्कृतज्ञानां गीता वर्तते। गीता श्रीमद्भगवद्गीते यथा वा श्रीमद्भगवद्गीता सर्वैरपि पठ्यते तवदेव संस्कृतैरपि संस्कृतज्ञैः एतद् सर्वमपि सावधानचेतसा पठनीयम्। ते किं लिखन्ति तावत् शृण्वन्तु भवन्तः। दिव्यभारत्या सन्देशः प्रेषितो हि ते। अच्छा, एतस्मादपि प्राक् किञ्चित् वक्तुमहम् ईहे। कविः एव स्वकीयः भावः पात्रव्याजेन स्वकीय काव्ये प्रकटीकरोति। एतेषाम् एतत् काव्यं यत्र सरस्वती सुरभारती रात्रौ स्वप्ने समागत्य संदिशति इमं गुरुवर्यं यद् भवान् एतत् करोतु, भवान् एतत् करोतु। अस्माकं देशे मम सुरभारत्याः ईदृशी दयनीया दशा जाता वर्तते। किं भवान् करोति, किं वा संस्कृतज्ञाः कुर्वन्ति। अतः रचनाकारः न भूत्वा सन्देशवाहको भूत्वा इदानीं सर्वमपि विरचयति। तत्रादौ एव यल्लिखितं तत् शृण्वन्तु भवन्तः। दिव्योऽयं सुरभारत्या सन्देशः प्रेषितो हि ते अपि कार्यशतं हित्वा ध्येयः श्रेयोभिलाषिभिः। कार्यशतमपि हित्वा सर्वैरपि अयं ग्रन्थः अध्येतव्यः। किन्तु किं जातमस्ति, इतिहासग्रन्थाः भवद्भिः अवलोकनीयाः अस्माकं देशस्य। किमस्य ग्रन्थस्य क्वचित् चर्चा वर्तते। अयमस्ति अस्माकं संस्कृतज्ञानामपि कश्चन भावः। अस्य ग्रन्थस्य तथाविध यदि प्रचारः अभविष्यत् देशे तर्हि संस्कृतस्य दशा इदानीं यत्र क्वचिदपि दयनीया वर्तते एतादृशी न अभविष्यत् इति अहं सर्वं वक्तुमिहे। वयं प्रचारकाः इदानीं तत्कर्मणि संलग्नाः स्म इति अहं वक्तुं शक्नोमि। अग्रे श्रूयताम्। इयं संस्कृतशिक्षाया गीता संस्कृतसेवकैः। इयं संस्कृतशिक्षाया गीता संस्कृतसेवकैः समस्तैः श्रद्धया भक्त्या पठनीया मुहुर्मुहुः। अत्र तु आदौ तेषां प्रास्ताविकं यदस्ति तदेव अहं पठामि। सर्वसिद्धि चैषा दुर्गा सप्तशती यथा। सर्वसिद्धिकरी चैषा दुर्गा सप्तशती यथा आत्मनः संस्कृतस्यापि जपनीया हितैषिभिः। अस्य प्रकरणेषु यः विषयः निर्धारितः तत्र तावत् अग्रे भवन्तः शृण्वन्तु। इति वदन्ति यत् मदीयं वक्तव्यं कटुकम् अस्ति, किन्तु किं कटुभाषणम् आवश्यकं न भवति। यदा व्रणः भवति शरीरे शल्यक्रिया या भवति सा शल्यक्रिया आनन्दकरी भवति किं? नैव आनन्दकरी, किन्तु शल्यक्रिया आवश्यकी भवति। यद्यप्रियं भवतु वा कटुवा नितान्तम्, यद्यप्रियं भवतु वा कटुवा नितान्तम् वक्तव्यमेव समये सुधिया हितं यत्। यद् हितकरं वक्तव्यं तत्तु वक्तव्यमेव। यः सम परामृशति तस्य परामर्शस्य आवश्यकता न भवति। का वर्षा जब कृषि सुखाने। नूनं व्रणेषु परिणाम हितावहापि शल्यक्रिया भवति हि सुखदा कदा। मान्याः वैदर्भीरीतिमन्तः किंच प्रसाद गुणोपेताः। अर्थांतर न्यासालंकार प्रियाः अस्माकं गुरुवर्याः अस्मिन् काव्ये सर्वाण्यपि तत्त्वानि अन्वेष्टुं भवन्तः शक्नुः। यथा वा अस्माकं ऋग्वेदस्य अष्टममण्डलस्य अन्ये 8:11 इत्यत्र लिखितमस्ति काव्यः कविः वचः मधुमत्
अशंसीत। अत्र यः काव्यः इति प्रयोगः कृतः वर्तते। वैदिक ऋषिभिः स शब्दः यद्यपि उष्णा इत्यस्य बोधकः वर्तते, किन्तु मधुमद वचः काव्यम्। यथा वा अस्माकं पंडितराज महोदयः काव्यशास्त्रिणः रमणीयार्थ प्रतिपादकः शब्दः काव्यम्, यथा वा अस्माकं आचार्य विश्वनाथस्य लक्षणं वाक्यं रसात्मकं काव्यं, यथा वा अस्माकं महर्षेः आदिकवेः वाल्मीकेः तत्र लक्षणम् उदार पदावली वृत्तमेव। कदाचित् अयं भावः वर्तते पद्ये न स्मर्यते सम्यक्, किन्तु उदार वृत्तिवलितम् एव रचनम् अस्माकं काव्यं भवति इति। तद्वत् अस्ति अस्माकं गुरुवर्याणाम् एतत् महाकाव्यम्। मान्याः सरस्वती ब्रवीति स्वप्ने गुरुवर्यमागत्य निश्चयवती बहु दुःखिनी सा। इत्थं विनिश्चयवती बहु दुःखिनी सा मामेव वाहक पदे विनियोजयन्ति स्वप्ने प्रकाशित मनोगत सर्वभावा। स्वप्ने प्रकाशित मनोगत सर्वभावा संदेश जातमिदम अश्रुमुखी बभासे। तत्र अश्रुमुखी सरस्वती आगत्य अस्य गुरुवर्यस्य तत्र स्वप्ने किंचित् ब्रवीति, याचनां कुरुते। अयं महाकविः अस्याः याचनाम् अंगीकृत्य संदेशवाहको भूत्वा सम्पूर्णस्यापि देशस्य भ्रमणं करोति, संस्कृतस्यैव प्रसारं करोति। अग्रे अस्य महाकवेः कल्पना कीदृशी वर्तते? अयं वाञ्छति अस्माकं देशस्य आचार्याः शङ्कराचार्य समाना भवेयुः, तिलक सदृशा भवेयुः, मालवीय समाना भवेयुः, सायण चाणक्य समाः भवेयुः। पद्यं पठन्तु शृण्वन्तु वा भवन्तः सुरभारती सन्देशस्य। यादृशः शङ्कराचार्यः चाणक्यः सायणस्तथा तिलको मालवीयश्च तादृशाः सन्तु पंडिताः। इयं भावना सुरभारत्या श्राविते गुरवे। अहं चिरप्रज्ञाता भवतां सुरभारती विनिवेद्य किमप्यद्य निवेदयितुमुत्सहे। तद्दत्वा समयं कञ्चित् अवधान पुरस्सरम् आकरणीयुर्भवन्तश्चेत् महती यं कृपा भवेत्। सुरभारती संदेशवाहकम् एवं श्रावयन्ती किमपि याचमाना दृश्यते। अहं बहुविधैः कष्टैः पीड्यमानाधुना भृशम्। अहं बहुविधैः कष्टैः, तत्र जानन्तु अयं ग्रन्थः 1965 इति वर्षे प्रकाशितः वर्तते। तस्मात् प्राक् अस्माकं देशे संस्कृतस्य कीदृशी दशा जाता आसीत्, कथम् अस्माकं देशस्य तत्र पंडिताः, संस्कृतसेवकाः, संस्कृतप्रचारकाः संस्कृतकर्मणि दत्तचित्ताः आसन्। अयं भावः गुरुवर्याणां मुखारविन्दात् सरस्वती व्याजेन इदानीं प्रकटीभवति। आकर्णयन्तु तावत् भवन्तः। अहं बहुविधैः कष्टैः पीड्यमानाधुना भृशं चिन्तया च विशुष्यन्ति क्षयं यामि दिने दिने भवतामेव भृत्यर्थम्। अयि पंडिताः, संस्कृत सेवानुरागिणः व्रतिनः, भवतामेव भूत्यर्थं, भवतामेव वृद्धये, भवतामेव मानार्थं निखिलोऽयं श्रमो मम। भवन्तो मम माहात्म्यं सुरभारती ब्रवीति यत् सभायां गोष्ठीषु अन्यत्र वा भवन्तः तु मम माहात्म्यं वर्णयन्ति, किन्तु कर्मणि किमस्ति नास्ति। भवन्तो मम माहात्म्यं वर्णयन्तु अन्यसन्निधौ मम माहात्म्यं वर्णयन्तु भवन्तः स्वयं नैव वदन्ति इति कियती यं विडम्बना। अतः अस्माकं कर्तव्यमस्ति यत्र यत्र क्वचिदपि अस्माकं संस्कृतज्ञ जनः परिचितः मिलति तत्र संस्कृतेनैव वाग्व्यवहारः अस्माभिः विधेयः। सर्वे विद्यार्थिनो मे स्युः शक्ताः संस्कृत भाषणे। अस्य महाकवेः अयं तत्र प्रथमः सन्देशः प्रथम प्रकरणस्य संस्कृत वाग्व्यवहार विषयकः वर्तते। अस्य तत्र कल्पना वर्तते यत् सर्वे विद्यार्थिनो मे स्युः शक्ताः संस्कृत भाषणे कथं नैतादृशी श्रद्धा भवतां हृदि जायते। अस्माकं संस्कृतज्ञाः गुरवः विद्वांसः पाठशालायां विश्वविद्यालये यत्र क्वचिदपि केवलं हिन्द्याम् आङ्ग्लभाषायामेव संस्कृतमपि पाठयन्ति।
एतत्तु दर्शम दर्शम अस्य महाकवे पीड़ा बलवती भवति किंतु सुरभारती व्याजेन अयम महाकवि वर्णयति सुरभारती संदेशे अग्रे भवन्तः शृण्वन्तु अस्य महाकवि हृदि वेदना वर्तते यदि कश्चित् गुरुः कक्षायां वदति आओ जाओ अनेनापि अयं विषीदति भवद्भिर्यन्मुखेनैव आओ जाओ निगद्यते भवद्भिर्यन्मुखेनैव आओ जाओ निगद्यते आगच्छ गच्छेति कथम तन्मुखे नैव उच्यते तन्मुखे नैव नुच्यते अतः अस्माभिः सर्वथा ये संस्कृतं जानन्ति तैः साकं तु संस्कृते एव वाग् व्यवहारः विधेयः अयं मन्ये प्रसिद्धेषु वृत्तेषु रचनां कर्तुं प्रवीणः वर्तते इदानीम् आकर्णयन्तु किञ्चित् अन्यदेव वृत्तं स्थाने स्थाने पथि पथि गृहाभ्यन्तरे वा गृहे वा याचना वर्तते गुरुवर्यस्य सुरभारती संदेश महाकाव्ये स्थाने स्थाने पथि पथि गृहाभ्यन्तरे वा बहिर्वा गोष्ठ्यां गोष्ठ्यां सदसि सदसि प्रान्तरे वाङ्मये वा प्रान्तरे वापणे वा आपणे वा यत्र क्वापि प्रणयिनी जने संगते संस्कृतज्ञे यत्र क्वापि प्रणयिनी जने संगते संस्कृतज्ञे वार्तालापो भवतु भवतां देववाणी विशिष्टः अयमस्ति आग्रहः सुरभारत्याः आग्रहः संदेशवाहकस्य महाकवेः तत्र लेखन्या इदानीं तत्र श्राव्यमाणः वर्तते अग्रे पश्यन्तु वाग्व्यवहार विषयम् एव आदाय एते महाकाव्येऽस्मिन् लिखन्ति इदं खलु महत्पापम् आदौ यतैः निवेदनं कृतमस्ति यत् मदीयं वक्तव्यं कटु भवितुमर्हति किन्तु भवद्भिः सर्वैरपि शोढव्यम् अहं निजार्थं न अहं स्वकीयाय तत्र स्वकीयमेव लाभं दृष्ट्वा न ब्रवीमि अहं तु समाजस्य हितं पश्यन् ब्रवीमि इदं खलु महत्पापम् इयं निर्लज्जता परा इयं मे निर्ममा हत्या आंग्ल्या संस्कृत पाठनम् यदि कश्चित् संस्कृतज्ञः आंग्लभाषया यदि संस्कृतं पाठयति तत्तु अरुचिकरमिति कटुशब्दैः एतैः अनेन पद्येन व्यक्तीकृतं वर्तते सरल संस्कृतं प्रति एते निबद्धादरः आसन् एतेषाम् अस्ति यत् यत् कार्यं करोति पुनः पुनः करोति इति वाक्येन यदि पूर्णतां याति तत्र चर्करीति इति प्रयोगः सामान्य संस्कृतज्ञानां समक्षं नैव विधेयम् अनेन संस्कृतं कठिनमिति प्रवादः प्रसरति अतः एते लिखन्ति अत्र शृण्वन्तु तावत् बहुना तु मया दृष्टो यं लोगन्तोऽधिकादरः बहुना तु मया दृष्टो यं लोगन्तोऽधिकादरः करोतीति विहाय इति चर्करीति इति यद्यते अत्र अनेन हि दोषेण भवद्भिः सरलाप्यहम् सुरभारती ब्रवीति अनेन हि दोषेण भवद्भिः सरलाप्यहम् कठिनेति कलंकेन समाजे मलिनीकृता अतः अस्माकं संस्कृतज्ञानामपि एतत् दायित्वं यत्र नव्याः संस्कृत जिज्ञासवः सन्ति तत्र सरलं संस्कृतं भाषणीयं वक्तव्यं यत्र पंडिताः वा स्युः तत्र पाण्डित्य प्रदर्शनं तु करणीयमेव अत्र आग्रहः एव एतेषाम् एतत् पद्यं यदि ममोन्नयने भवतां स्पृहा यदि ममोन्नयने भवतां स्पृहा द्रुतविलम्बितम् एतदस्ति यदि ममोन्नयने भवतां स्पृहा कठिनतामपनीय तदाद्रुतम् यत् संस्कृते काठिन्यं वर्तते तदपाकृत्य भवद्भिः संस्कृत प्रचारः विधेयः अयं भावः अस्मिन् तत्र प्रकटीकृतः प्रचलिता ललिता सरला शुभा मधुमयी बुधवाग् उपयुज्यताम् मधुमयी बुधवाग् उपयुज्यताम् अस्माभिः संस्कृतज्ञैरपि गृहेपि अस्माकं परिवार सदस्यैः साकमपि न तथाविधं भाष्यते एतदपि एते अस्मिन् महाकाव्ये लिखन्ति नहीं उस्ताद शब्दो वा विद्यालये नहीं उस्ताद शब्दो वा नवा टीचर मास्टरौ गुरु शब्दग निष्ठाया अर्हतः षोडशीं कलाम् गुरु शब्दोच्चारणे यादृशः भावः प्रकटी भवति उस्ताद मास्टर टीचर शब्द प्रयोगे तादृशः भावः नैव लब्धुं शक्यते अतः अस्माभिरपि अयं तत्र
बोधव्यः वर्तते विषयः। धर्मपत्नीति शब्देन व्यक्ता या भव्य भावना। कश्चन गृहस्थः स्वकीय गृहे धर्मपत्नी शब्द प्रयोगम यदि करोति तेनैव आनन्दः। विवि वाइफ इति कथनेन संस्कृतज्ञस्य आनन्दः नास्ति। अयं भावः एभिः गुरुभिः अस्मिन् महाकाव्ये प्रकटीक्रियते। आकर्ण्यतां भवद्भिः। धर्मपत्नीति शब्देन व्यक्ता या भव्य भावना विवि वाइफ शब्दाभ्यां सालब्धुं नैव शक्यते। भवन्तस्तु पठित्वा मां भूत्वा चाध्यापकास्तथा। अत्र रोषः प्रकटीकृतः अस्मिन् महाकाव्ये। भवन्तस्तु पठित्वा मां भूत्वा चाध्यापकस्तथा एतस्मिन् विषये सर्वे निश्चिन्ताः हन्तशिरति। कथं वा भवद्भिः इदानीं शयनं क्रियते न भवतु। अस्मिन् महाकाव्ये अस्य महाकवे या कल्पना वर्तते, के तदानीं संस्कृतज्ञाः प्रचारकाः आसन्, केषां वाचि संस्कृतं नृत्यं कुर्वदासीत् तेषां नाम पद्येनैव रचितं वर्तते। श्रद्धानंद, दयानंद, विवेकानंद, तिलक, मालवीय, राधा कृष्णन, गांधी, पटेल, राजेंद्र, काटजू, अरविंद घोष, रविंद्र, सावरकर, चटर्जी, मुखर्जी, पणिक्कर, वासुदेव शरण अग्रवाल, नरेंद्र देव, संपूर्णानंद, गोलवलकर, गिरिधर शर्मा प्रभृतयः अनेके इदानीं संस्कृतज्ञाः सन्ति। ये संस्कृते एव सर्वं कुर्वन्ति, संस्कृतं प्रचारयन्ति स्वकीयया वाचा। अतः अन्ये कथं न एतत् कुर्वन्ति, अयं तत्र भावः अत्र प्रकटीकृतः वर्तते। परं प्रचारकालेऽस्मिन् आलस्यं भवतामिदम्। इदानीमपि वयं पश्यामः यत्र क्वचित् कश्चित् जनः यदि तत्र पदं विनैव आकार्यते, स जनः यदि प्रतिवेशी वर्तते, प्रकोष्ठं तत्र निकषा एव सम्मेलनं जायमानमस्ति, स जनः गृहात् न उपसरपति। कथमो इयं भावना संस्कृतज्ञानां ह्रास कारणं संस्कृतस्य वर्तते। अयं गुरुः, अयं महाकविः अनुनयं करोति, एवम् अस्माभिर्न विधेयम्। यत्र अहम् अध्यक्षः भविष्यामि, यत्र वा सभापतिः, यत्र वा मुख्यातिथिः, तत्रैव गमिष्यामि। अयं संस्कृतज्ञानां भावः एव संस्कृतसम्मेलनेषु, संस्कृतकार्येषु तत्र अल्पीयसी संख्या भवति इति दर्शयति। निस्सार्यमामथ च केवलम् आङ्ग्लभाषा। एतत् पद्यं तु अत्यन्तमेव प्रोत्साहनपरकम् अस्ति। संस्कृतज्ञाः किं कुर्वन्ति? भवतु नाम अत्र दुराग्रहः नास्ति महाकवे यत् संस्कृतज्ञानां सन्ततया केवलं संस्कृतमेव पठतु, किन्तु संस्कृतं तु जानीयात्, स्वल्पमपि जानीयात्। अत्र दुःखं प्रकटीकृतं महाकविना। निस्सार्यमामथ च केवलम् आङ्ग्लभाषा मध्याप्य। निस्सार्यमामथ च केवलम् आङ्ग्लभाषाम् अध्याप्य धर्म विमुखाश्च सुतान् विधाय हाहन्त यूयमपि भौतिकभूतिलुब्धाः। इदानीं संस्कृतज्ञाः अपि भवतिकभूतिलुब्धाः। मा पण्डिता भवत नास्तिकभावभाजः, मा पण्डिता भवत नास्तिकभावभाजः। मान्याः गुरुवर्याणाम् आचार्य वासुदेव द्विवेदी महोदयानाम् अयं सुरभारती सन्देशः अन्यतमः ग्रन्थः वर्तते। यत्र क्वचिदपि इदानीं तु काशी हिन्दू विश्वविद्यालये अत्र शोधकार्यमपि क्रियमाणं वर्तते। यद्यपि देशस्य एकस्मिन् विश्वविद्यालये अयं ग्रन्थः प्रस्तावितः, किन्तु तत्र समितौ ये केचन अपि आसन् तैः किमपि अनुभूतम्, अतः नायं ग्रन्थः तत्र शोधकार्याय भवतु इति तैः कश्चन निर्णयः तत्र श्रावितः, किन्तु नास्ति बाधा। एते अग्रेपि यदि समयस्य संकेतः तत्र करणीयः, यतोहि विषयः विशालः, भवताम् आदेशः अपि अस्माभिः पालनीय एव। विद्यार्थिनो यदि न अत्र हृदयोद्गारः केन प्रकारेण प्रकटीकृतः वर्तते इति आकर्णयन्तु भवन्तः। विद्यार्थिनो यदि न हन्त भवन्ति विज्ञा विद्यासु शिष्टचरिता व्यवहारदक्षाः किं तेन हन्त पठितेन किमुश्रमेण, किं तेन पठितेन किमुश्रमेण विद्यालयेन किमु वा किमु पंडितेन। अयं गुरुवरः, अयं महाकविः अस्य सुरभारती सन्देशस्य महाकाव्यस्य अनेन पद्येन एतत् श्रावयति यत् अस्माभिः संस्कृतज्ञैः पंडितैः विद्वद्भिः तत्र प्रयत्नः विधेयः, सफलः प्रयत्नः विधेयः।
न तो निरर्गलः प्रयत्नः विधेयः यतो हि कार्यं क्रियते न लाभः प्राप्यते अत्र अयमेव भावः वर्तते। मान्ये तत्र एतदपि भवन्तः एकं पद्यम् आकर्णयन्तु। अस्मिन् महाकाव्ये गुरुवर्यैः एतद् अनुभूतम् अस्ति यत् अस्माकमेव संस्कृतज्ञानाम् आलस्य कारणातेव संस्कृतम् इदानीं क्षीयमाणं वर्तते। संस्कृतस्य रक्षा अस्माभिरेव कर्तुं शक्यते न केन अन्येन जनेन। कालेऽस्मिन् निजदेश जाति विषये कर्णे पिधायाङ्गुलिः। अयि पंडिताः इदानीम् अस्माकं देशः स्वतन्त्रः जातः वर्तते। अस्मिन् काले अपि यदि भवन्तः कर्णपिधानं कृत्वा शयनं करिष्यन्ति तर्हि कः आगत्य देशस्य उद्धारं करिष्यति? अनेन शार्दूल विक्रीडित छन्दसि तत्र रचितेन पद्येन भवन्तः भावं ज्ञातुमर्हन्तु। कालेऽस्मिन् निजदेश जाति विषये कर्णे पिधायाङ्गुलिः नेत्रे चापि निमील्य वाचि निपुणं दत्त्वा दृढामर्गलाम्। श्रीमन्तो यदि शेरते सुखमये शय्यातले पंडिताः स्वं देशं प्रति भो भवेदयमहो विश्वासघातः महान्। अयि पंडिताः इदानीं संस्कृतं ह्रासं प्रति गच्छद् वर्तते इति ज्ञात्वापि भवन्तः स्वकीय विष्टरे शयानाः सन्ति तर्हि तु विश्वासघातः वर्तते। महोदयाः किं वा वदेयम्? अस्य महाकवेः अयं ग्रन्थः अपूर्वः वर्तते। एवमेव प्रकारेण एकम् अपरमपि एतेषां सर्जनं वर्तते अद्यापि नामकम्। तत्र तु एतैः आजीवनं या यात्रा कृता वर्तते सा यात्रा वर्णिता वर्तते। किं अनुभूतं गुरुवर्यैः स्वकीय जीवने एतत् सर्वमपि एतत् काव्यं श्रावयति। प्रतिपद्यम् अद्यापि शब्दस्य प्रयोगः अस्माभिः द्रष्टुं शक्यते। अहं तु एतद् निवेदनं करोमि यत् अस्माभिः सर्वैरपि संस्कृतज्ञैः एतत् महाकाव्यद्वयम् एतत् तु खण्डकाव्यं वक्तुं शक्यते अद्यापि नामकं, किन्तु सुरभारती यद् काव्यं तत्तु अस्माभिः पूर्णरूपेण महाकाव्यम् इति शक्यते। अन्तेपि अहं किमपि वक्तुम् इच्छामि, यदि भवद्भिः समयः तत्र प्रदीयते तर्हि भवन्तः शृण्वन्तु। यः विषयः अस्माभिः तत्र प्रोक्तः तत्पद्यमत्र वर्तते। नाहं सभापतिर्मन्त्री नाधिकारी कश्चन न तत्र समयो मह्यं प्रदत्तो भाषितुं तथा। एवं विचिन्त्य पंडिताः सभां प्रति नोपसर्पन्ति। न वा निमन्त्रणं लब्धं नो वा हूतो विशेषतः। न वा निमन्त्रणं लब्धं नो वा हूतो विशेषतः भोजनादि प्रबन्धस्य सम्यक् तत्र न जायते। एकं तत्र विशिष्टं भवन्तः शृण्वन्तु। घटना विशेषं वर्तते। गुरुवर्याः काशीतः देवर्यां प्रति गच्छन्तः आसन्, किन्तु मार्गे श्रुतं यत् गाजीपुरे संस्कृत सम्मेलनं भवति। यात्रां तत्र अपहाय त्यक्त्वा सम्मेलनं प्रति प्रस्थिताः। तत्र गत्वा च विद्वद्भिः अनुमोदिताः तत्र आमन्त्रिताः। संस्कृते एव ग्रामीण क्षेत्रे यदा एते भाषणम् अकुर्वन् तदानीं ग्रामीणाः अतीव प्रसन्नाः सञ्जाताः। ते तत्र अजानन् यत् संस्कृतमपि इदानीम् उच्यते। अयमासीत् संस्कृत प्रचार दक्षः अस्माकं सर्व संस्कृत प्रचार कर्म कुशलः गुरुवर्यः। इदानीम् अस्माकं बुद्धि सुनः दृष्टिपथम् आयान्ति। यदि आदेशः स्यात् तर्हि पञ्चपद्यानि अस्य महाकाव्यस्य अहं वक्तव्यरूपेण इव प्रस्तौमि। भूयांसोऽनेन रोषेण विद्वांसो जातमत्सराः। विदुषाम् अस्माकं प्रायशः एवमेव अस्मिंश्चित् अपि सम्मेलने भवन्तः अवलोकयन्तु संख्या कियती भवति। कथम् एतत् इयं भावना अस्माभिः हृदयात् तत्र अपाकरणीया। भूयांसोऽनेन रोषेण विद्वांसो जातमत्सराः सभा सम्मेलनादिभ्यो दूरे तिष्ठन्ति सर्वदा। एभ्य एव तु हेतुभ्यस् तथा अन्यस्य वसात् क्वचित् पंडितानां सभा काचित् सर्वदा न चलत्यहो। अस्तु, अस्माकम् अयं भावः यत्
सुरभारती संदेशः गीतावत् अस्माभिः सर्वैरपि पठनीयः श्रवणीयः यथा नैव अस्माकं संस्कृतस्य प्रचारः संस्कृतस्य संरक्षणं संस्कृतस्य संवर्धनं वा भविष्यति। मान्याः अयं तथाविधः महाकविः आसीत् यद् विवाहे लब्धं स्वर्णमयम् अङ्गुलीयकमपि पुस्तकक्रयणाय एव विक्रीतवान् अस्ति। कश्चित् संस्कृतप्रचारे लग्नः भविष्यन्ति वा अन्ये न अहं सर्वान् उद्दिश्य ब्रवीमि, किन्तु अयम् एवं विधः आसीत् यस्य भावः सुरभारती संदेश महाकाव्ये इदानीम् अस्माभिः श्राव्यमाणः श्रूयमाणः च वर्तते। अन्ते एतदेव एकं पद्यं ब्रवीमि। विना वेदं विना गीतां विना रामायणीं कथां विना कविं कालिदासं भारतं भारतं नहि भारतं भारतं नहि। अयमेव सन्देशः। किञ्च अयं च स्वकीय काव्यमाध्यमेन भारतस्य अखण्डतामपि प्रतिपादयति। सर्वत्र अस्य काव्यस्य एकः एव विषयः भारतीयैकता साधकं संस्कृतं भारतीयत्व संस्कृतं ज्ञानपुञ्ज प्रभादर्शकं संस्कृतं सर्वदानंद संदोहदं संस्कृतं। नगरे नगरे ग्रामे ग्रामे तो संस्कृतवाणी सदने सदने जन जन वदने जयतु चिरं की सत्यशील सौंदर्य समीरा ज्ञान जलागति सारा छल छल कल कल प्रवहतु दिशि दिशि पावन संस्कृति धारा पावन संस्कृत धारा। केवलं संस्कृते एव काव्यं न खदयं महाकविः हिन्द्यामपि हिंदी माध्यमेनापि संस्कृत स्वरं मुखरीकृतवान् वर्तते। घर घर संस्कृत का प्रचार हो, वेदों का उद्घोष मधुर हो, उपनिषदों का पाठ प्रचुर हो, गीता रामायण भारत की वाणी ही सब ओर मुखर हो, कालिदास की रसधारा से पिछिल पथ भूखा अपार हो, घर घर संस्कृत का प्रचार हो, घर घर संस्कृत का प्रचार हो। अयमान्याः विद्वांसः भवन्तः एकदा अस्य महाकवेः षष्टिमिताः ये ग्रन्थाः सन्ति तान् ग्रन्थान् स्वकीय संस्थाने तत्र आनीय पठन्तु पाठयन्तु अस्य प्रचारं प्रसारं वा कुर्वन्तु। अयमेव भावः अस्माकं हृदयस्य वर्तते। अन्यत् न किमपि अहं वक्तुमिहे। अस्माकं सर्वेपि गुरवः अत्र उपस्थिताः सन्ति। मान्याः प्रमोद चंद्र मिश्र महोदयाः, नारायण नमोदरी महोदयाः, अस्माकं शतपथी महोदयाः तु यात्रायामेव सन्ति। सुहृदाः शिशव तत्र छात्राः शिष्याः अपि उपस्थिताः सन्ति। अस्य महाकवेः आचार्य वासुदेव द्विवेदिनः गुरुवर्यस्य अहम् अन्तेवासी अरविन्द तिवारी एतावन्मात्रमेव उक्त्वा स्वकीयां वाणीम् अवसाययामि। अहं मन्ये समयः पूर्णतां प्रति गतः वर्तते इति। बुद्धेश्वर जी। बहुशोभनं। भवन्तः वासुदेव द्विवेदिनः विषये तेषां काव्यविषये भवन्तः सम्यक् आलोचितवन्तः। उत्तरप्रदेशे देवरिया इत्याख्ये स्थाने मार्च मासस्य 9 दिवसे 1914 ख्रीष्टाब्दे कवेः जन्म इति भवन्तः उक्तवन्तः। तत्र स्वतन्त्रता संग्रामस्य सैनिकाः इमे आसन्। तत्र भारत छोड़ो आन्दोलने अपि इमे योगदानं कृत्वा भारतस्य स्वतन्त्रतायै एषां महत् अवदानम् आसीत् इति भवन्तः उक्तवन्तः। तत्र एषां 6 ग्रन्थाः सन्ति। तत्र एकं खण्डकाव्यं, पुनश्च तत्र संस्कृत वाग् व्यवहार संस्कृत सुरभारती संदेशः इति तु महाकाव्यं, तत्र 1960 श्लोकाः सन्ति। तत्र प्रथम अधिकरणे यथा भवन्तः आलोचितवन्तः संस्कृत वाग् व्यवहार विषये तत्र चर्चा वर्तते। इमे कवयः अप्रिय सत्यवादिनः आसन्। तत्र कथं संस्कृतस्य प्रचारः भवेत्, संस्कृतस्य प्रसारः भवेत्, कथम् अस्माकं संस्कृतज्ञानम् आलस्यं
आलस्यवशात् संस्कृतस्य प्रचार प्रसार न भवति, तत्र चर्चा वर्तते कथम् अस्माकं कक्षायां वयम् आङ्ग्लभाषया वा हिन्दीभाषया शब्दान् व्यवहरामः, तेषाम् इमे विरोधं कृतवन्तः। अस्मिन् विषये भवन्तः बहु सम्यक् आलोचितवन्तः। एतेषां काव्ये वैदर्भी रीति वर्तते, अर्थान्तरन्यासः अलङ्कार वर्तते, गीतावत् पठनीयम् एषां काव्यं सुरभारती सन्देशमिति भवन्तः उक्तवन्तः। पुनश्च तत्र खण्डकाव्यम् अपि एकं वर्तते अद्यापि, तत्र द्वितीयग्रन्थः तस्य अनुभूतेः वर्णनम् एतत् अस्मिन् काव्ये वर्तते। मन्ये अत्र ये शोध छात्राः सन्ति, गवेषकाः सन्ति, ये तावत् मार्गदर्शकाः सन्ति, तेषां कृते अस्माकम् आलोचनं महत् उपकाराय भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। अत्र अस्माकम् अरविन्द कुमार तिवारी महोदयः बहु श्रमं स्वीकृत्य अस्माकम् आमन्त्रणं स्वीकृत्य अत्र आगत्य अस्माकं समीपे वासुदेव द्विवेदिनः काव्य विषये अत्र सम्यक् आलोचितवन्तः इति हेतोः व्यासश्री परिवार पक्षतः तेषां कृते साधुवादं कृतज्ञतां विनिवेदयामि। अपि च अत्र अस्माभिः सह ये तावत् संयोजिताः सन्ति तत्र बहवः शोधछात्राः, बहवः तत्र मार्गदर्शकाः, अशोक नायक महोदयः, अतनु आढ्य महोदयः, अतनु बंदोपाध्याय, बलभद्र करण विश्वनाथ महातो, तत्र चंद्रकांत दत्त शुक्ला महोदयः, तत्र धर्मेंद्र सिंह, अस्माकं सुनील देई महोदयः, झारखण्डतः गतिकृष्ण पाणिग्राही महोदयः, हरिश्चंद्र होत्रिपादाः अस्माकं तत्र सर्वेस्मिन् कार्यक्रमे योगदानं कुर्वन्ति। पुनश्च कुलदीप कुमार महोदयः दिल्लीतः, केरलतः नारायण नंबूदरी महोदयः, अत्र अस्माकं सांस्कृतिक एक्सप्रेस इत्याख्येन प्रसिद्धाः आचार्य सत्यनारायण आचार्य महोदयाः, ते अस्माभिः सह संयोजिताः सन्ति। महत् सौभाग्यम् अस्माकम्। अत्र संतोष चतुर्वेदिनः, शोभा मंडल, सुजित मिश्र महोदय अपि अत्र अस्माकं मित्रमणयः अत्र संयोजिताः सन्ति। पुनश्च तत्र बहवः रुम्पा सरकार, आशीष कुमार त्रिपाठी, एते सर्वे अत्र संयोजिताः सन्ति। एते सर्वे बहु समयं यावत् धैर्यपूर्वकं श्रुतवन्तः अस्माकम् आलोचनम् इति हेतुः व्यासश्री परिवार पक्षतः तेषां कृते साधुवादं कृतज्ञतां धन्यवादं च विनिवेदयामि। इदानीम् आगामिनि भानुवासरे अस्माकं कार्यक्रमः कः अस्ति अस्मिन् विषये यदि काचित् सूचना वर्तते तर्हि इदानीम् अहम् अनुरुन्धे अस्माकं समन्वयक महोदयान् षडङ्गिवर्यान् ते अत्र कृपया सूचयन्तु, अन्यथा अग्रे सरामः। अरविन्द तिवारी महोदयः इमे गवेषकाः कवयश्च। मासान्तमेलनं भवति इति अस्माकं वासुदेव द्विवेदी महोदयानाम् उपरि या चर्चा कृता, इमे साक्षात् गुरवः तथैव छात्राः अपि। भारतस्य कृते प्राणः, भारतस्य श्रीवृद्धेः संस्कृतस्य या भूमिका वर्तते तां भूमिकां सम्यक्तया उपस्थापयितुम् इदानीमपि गुरुचरणानां यत् तेजः तत्तु स्फूर्तिमिव अरविन्द तिवारी महोदयानां भाषणे अस्माभिः एव परिलक्ष्यते। आगामिन् अवसरे प्रीति पूजारा महोदया अस्माकं मुख्यालोचिका भवति। गुर्जर प्रदेशस्य वैशिष्ट्यं मुररीकृत्य तत्र कविनां नाम न प्रदत्तं, तेषाम् उपरि एव चर्चा भविष्यति। अरविन्द तिवारी महोदयानां कृते बहुशः धन्यवादाः। पुनश्च देवा प्रसाद द्विवेदी महोदयाः सन्ति, स्वामी शिवजी उपाध्याय महोदयाः सन्ति, अन्येपि बहवः विद्वांसः अस्माकं बनारस परम्परायां वर्तन्ते। तेषाम् उपरि यदि दक्षाः वक्तारः भविष्यन्ति तेषां कृते अपि आह्वानम् अरविन्द तिवारी महोदय संयोजनं करिष्यन्ति। परवर्ति गुरुदेव यतोहि अस्माकम् उद्देश्यं भवति यत्र संस्कृतज्ञानां समवायः संस्कृत्यानामपि समवायः। येषां काव्यानाम् उपरि चर्चा न भवति तेषां काव्यानाम् उपरि गवेषणं भवति। अत्र तु 20 जनाः सन्ति, नाम भवन्तः चिन्तयन्तु 20 जनाः सन्ति,
कथमिति कृते अत्र मार्गदर्शकाः सन्ति, तेषाम् अधीने ते सन्ति। इदानीं सर्वत्रैव ते विषयम् अन्विषन्ति, कुत्र विषयाः सन्ति। अपि च कुत्र कुत्र केन प्रकारेण संस्कृतस्य रचना जाता तस्यापि अपेक्षा वर्तते। यतोहि अस्माभिः एकदा उद्घोषणं कृतं, संस्कृतस्य सुवर्णयुगः भवति अयमेव युगः। संस्कृतस्य बह्व्यः रचनाः सर्वत्र वर्तन्ते, किन्तु सम्मुखं नागच्छति। एतदर्थम् अस्माकम् अयं प्रयासः बहवः गुरवः अस्माकं सन्तोष कुमार शुक्ल महोदय तेपि महान्तः विद्वांसः कुर्वन्ति। अतः अस्माकम् अनुरोधः अनेनैव क्रमेण वयं तावत् 100 व्याख्यानम् आदौ करिष्यामः, तदनन्तरं पुनस्तदि अपेक्षा भवति चेत् तर्हि वयं करिष्यामः। इदानीं शान्तिपाठस्य कालः समागतः। सर्वेभ्यः धन्यवादाः। उमाकान्त पण्डा महोदय अस्माकं व्यासश्री परिवारस्य एवं महर्षि व्यासदेव राष्ट्रीय गवेषणा केन्द्रस्य निर्देशकाः सन्ति। अहम् अनुरुन्धे ते शान्तिमन्त्रम् उपस्थापयन्तु। पण्डा सर। मन्ये पण्डा महोदयाः न दृश्यन्ते पटले, तु गतिकृष्ण महोदयाः सन्ति। गतिकृष्ण महोदय शान्तिमन्त्रम्। आम् महोदय, हरि ओम्। आम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम देहु शान्तिरन्तरिक्ष शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्ति ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ओम शान्तिः शान्तिः शान्तिः। धन्यवाद। सर्वे अनम्यूट कुर्वन्तु। विश्व कल्याणार्थमेव वयं तावत् प्रार्थनां करिष्यामः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् शान्तिः जयतु भारतम जयतु संस्कृतम् अमरवाणी व्यासायनम् जयताम्। सर्वेभ्यः